ओम एकदंतं चतुर्भुजं राजं विजयदायं भजञ्जवदमस्य विभ्राणमूलिकध्वजं रक्तं गङ्गोदरं सूर्यकर्णकं रक्तवासं रक्तगन्धाङ्गलिप्ताङ्गं रक्तपुष्पैर्भूषितं भक्ताङ्गं रक्तगन्धाङ्गलिप्ताङ्गं रक्तपुष्पैर्नमस्ते यस्तनमोदाय शरीर किन्दवेदि यामिददिना समयामि आधेन समयामि भद्रा समयामि भगवतेन समयामि आभोजिष्ठामयो भवानुरा आभोजिष्ठामयो भवः ईश्वरीं सर्वभूतानां स्वामिः वक्मये प्रियां श्रीगन्धां धारयामि गन्धस्योपकरणार्थे हरिद्राय गङ्गोलेपं समर्पयामि सुमङ्गलयुक्तसूर्यमाङ्गाय स्वामी देवताभ्यो नमः सुगन्धद्रव्याणि समर्पयामि आयनेते परायणे केतुर्वारोहन्तु पुष्पिणीः तथाच पुण्डरीकानि समुद्रस्य गृहाणि सिद्धिबुद्धिसमेत श्रीविनायक सिद्धिविनायक स्वामी देवताभ्यो नमः सुगन्धद्रव्याणि समर्पयामि जय बोलो गजानन भगवान की जय। सिद्धिविनायक स्वामी देवताभ्यो नमः एक सुगन्धद्रव्याणि समर्पयामि अर्धांग पूजां च करिष्ये ओम गणेशाय नमः पूजयामि एकदन्ताय नमः पूजयामि शूर्पकर्ण इतोपि गुरुंडे उडुप पूजयामि हेरंबाय नमः गणेश पूजयामि लंबोदराय नमः मडिमल्लु मोकालु కొడలు పూజాపూర్ణం పాదాలు పైన ఉంటాయి పాదాలు ఇటు ఇటు రెండు వైపులా వెళ్ళాలి రెండు కాళ్ళు దేవుడికి పాదాలు మడిమల్లు మోకాలు కొడలు शूर्पकर्णाय नमः पूजयामि बालेन्द्राय नमः ललाटं पूजयामि सर्वेश्वराय नमः शिरः पूजयामि।